ॐ नमः भगवते वासुदेवाय। श्रीमद्भगवते गीता अथो गीतार प्रथम अध्याय। अर्जुन विषाद योग। अयनेषु सर्वेषु यथा भागमवस्थितः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि। तस्य सञ्जनयन् हर्षं कुरु वृद्धो पितामहः। सिंहनादं विनोद्यस्यै शङ्खं दध्मौ प्रतापवान्। ततः शङ्खश्च भैर्यश्च पणवानको गोमुखः सहसैवाभ्यहन्यन्तः सशब्दस्तुमुलभवत्। ततः स्वतैर्हैर्युक्ते महती स्यन्दने स्थितौ माधवः पाण्डवश्चैव दिव्यौ शङ्खौ प्रददमतः। पञ्चजन्यौ ऋषिकेशो देवदत्तं धनञ्जयः पौण्ड्रं दद्मौ महाशङ्खं भीमकर्मावृकोदरः। अनन्तविजयं राजा कुन्तीपुत्रो युधिष्ठिरः नकुलः सहदेवश्च सुघोषमणिपुष्पकौ काश्यश्च परमेश्वासः शिखण्डी च महारथः धृष्टद्युम्न विराटश्च सत्यकिश्च पराजितः। द्रुपदो द्रौपदेयाश्च च सर्वशः पृथिवीपते सौभद्रश्च महाबाहु शङ्खान् दद्मुः पृथक् पृथक्। सघोषधृतराष्ट्राणां हृदयानि व्यदारयत् नभश्च पृथिवीं चैव तुमुल अभ्यनुनादयन्। अथो व्यवस्थितान् दृष्ट्वा धृतराष्ट्रान् कपिध्वजः प्रवृत्ते शस्त्रसम्पाते धनुरुद्यम्य पाण्डवः ऋषिकेशं तदा वाक्यम् इदमाह महीपते। ॐ सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्।